अस्तु मन्यः पठामः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितत्तुरितानि परासु वा यद्भद्रं तन्म आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् यस्य ज्ञानदया सिन्धोरगाधस्य नखाउणाः सेव्यतां क्षयोधीरा सर्षीयशामृताय च आ, नमः पाणिनिकात्यायन पतञ्जलिभ्यः शक्तिकृत्या सम्प्रदायकृतिभ्यो न ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। सर्वेभ्यः नमस्कारः। अस्माभिः गते पाठे यद्यत् पठितं तदेकवारं स्मरामः वयम्। अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्माकं क्रमे अस्य स्वर्गवर्गस्य एकचत्वारिंशः पाठः गतपाठः प्रवृत्तः, यत्र वयम् इन्द्रस्य नामानि पठन्तः स्मः। तत्र पञ्चत्रिंशत् नामानि इन्द्रस्य पठ्यमानानि सन्ति। तेषु गते पाठे जिष्णुर्लेखर्षभश्चक्रः, शतमन्युर्दिवस्पतिः, सुत्राम, गोत्राभिद्वज्री, वासवो, वृत्रः, वृषा इति श्लोकः पठितः। अद्य तावत् वास्तोष्पतिः सुरपतिः, बलारातिश्चीपतिः, जम्भभेदी हरिहयः, स्वारान्नमुचिसूदनः इति अग्रिमं श्लोकं वयम् अद्य पठामः। तत्र प्रथमः शब्दः तावत् वास्तोष्पतिः इति। तत्र हा, ग्रन्थकारः कथयति, व्याख्याता कथयति, वास्तोः अर्थात् गृहक्षेत्रस्य पतिः, अधिष्ठाता, वसन्ति प्राणिनः यत्र सः वास्तुः इत्युच्यते। वसुधातोः वसेरकारेणिच्च इति उणादिसूत्रेण तत्र तु प्रत्ययं कृत्वा तु वा तुन् वा वास्तुशब्दः सिद्धः भवति। उपधावृद्धिश्च अग्रे यदागमिष्यति तदा द्रक्ष्यते। अतः गृहक्षेत्रस्य पतिः नाम स्वामिः यः भवति, वास्तोः पतिः। वास्तोः इति षष्ठी अस्ति, तत्र षष्ठ्याः अलुक् प्रतिपाद्यते। वास्तोष्पतिगृहमेधाच्छता इति वचने निपातनात् अलुक् षत्वं च उच्यते। तस्याः षष्ठ्याः वास्तोस् इति भवति खलु, ङस् ङसिङसोश्चैतन्येन पूर्वरूपं यथा भवति तथा गुरोः इति। अतः तत्र षष्ठ्याः अलुक् किञ्च षष्ठ्याः सकारस्य षत्वं निपातनात् उच्यते इति केचन कथयन्ति। इणः परत्वात् कस्कादिषु चैतन्येन षत्वं भवति इति अन्ये केचन कथयन्ति। नाम उभयथापि अत्र मतभेदः अस्ति। अतः वास्तोष्पतिः इति रूपं सिद्धं भवति इन्द्रार्थे। सुरपतिः, सुरशब्दः पूर्वमागतः, पतिशब्दः तु बहुवारं चर्चितः। सुराणां पतिः सुरपतिः षष्ठी तत्पुरुषसमासः तावदेव। बलारातिः, बलस्य अर्थात् असुरस्य, बलशब्दः असुरशब्दार्थे अपि अस्ति, असुरशब्दार्थे अपि प्रयुज्यते। असुरस्य आरातिः, आरातिः नाम शत्रुः। आरातिः वा अरातिः वा, अरातिः इति अस्ति, न राति ददाति सुखम् इति। अरातिः शत्रुः।
आरातिः इत्यपि अस्ति। आङ् उपसर्गपूर्वकराधातोः क्तिन् प्रत्ययः। अरातिः अपि अस्ति, आरातिः अपि अस्ति, उभयथा अपि अस्ति। अतः उभयतापि शब्दे स्वीकारे षष्ठी तत्पुरुषसमासे बलस्य नाम असुरस्य अरातिः असुर बलारातिः नाम शत्रुः अस्ति खलु एषः असुराणाम् अतः शचीपतिः अग्रिमः शच्याः पतिः अस्य पत्न्याः नाम शची भवति अतः तस्याः पतिः शचीपतिः इत्यपि एकं विशेषणं शृणुमः। जम्भभेदी तद्विषये किं कथति। जम्भम् असुरम्। जम्भशब्दः अपि असुरशब्दार्थे दृश्यते। अग्रे कदाचित् चर्चा भवेत्। तत्र जम्भते जृम्भते वा जभिगात्र विराम इत्यनेन नन्दिग्रहीपचादिभिर्लिण्य च इत्यनेन पचि सति नाम अच् अच् प्रत्यये सति रदिजभौ रचित्यनेन अनुमागमे जम्भ शब्दः सिद्धः भवति। जम्भभेदी तर्हि जम्भम् अर्थात् असुरं भेत्तुं नाम तस्य विदारणं कर्तुं तं नाशयितुं शीलम् अस्य स्वभावः अस्ति। अतः उपपदसमासः अत्र जम्भ इति कर्म उपपदे जम्भम् इति कर्म उपपदे भिद् धातुः सुप्यजातुर्णि निस्थः छिल्य इत्यनेन निनि प्रत्ययः भवति। निनेः इन् अवशिष्यते जम्भ भिद् इन्। ततः अ, अ, उपधः गुणः भवति जम्भ भेद इन् जम्भ भेदिन् सुप्रत्यये जम्भ भेदी जम्बभेदी इति रूपं भवति सौ च इति उपधा दीर्घः विगं कृत्वा जम्बभेदी जम्बभेदिनो जम्बभेदिनः इत्यादीनि रूपाणि भवन्ति। ततः अग्रिमः अस्ति अत्र हरिहयः इति शब्दः। हरिहय तत्र उच्यते हरिः हयः यस्य। हम्म, हरिः तस्य अश्वः अस्ति। तर्हि हरिशब्देन अत्र किं ग्राह्यं पठामः किञ्चित्। त्वक्केशवालरोमाणि सुवर्णनाभानि यस्य तु हरिः सः वर्णतः अश्वस्तु पीतकौशेयसप्रभः। हम्म, ये हरिः हयः तु अश्वः भवति परन्तु अत्र कीदृशः हरिः विवक्षितः इति चिन्तनीयम् इतोपि शब्दकल्पद्रुमं पश्यामि। तत्र तु हरिः एव हयः यस्य इति उक्तम् इन्द्रः तत्सत्यं परन्तु हरिशब्देन किं ग्राह्यं स्वयं हरिः नाम भगवान् विष्णुः तु तस्य अश्वः भवितुं नार्हति खलु। त्वक्केशवालरोमाणि सुवर्णनाभानि यस्य तु सम्यक् अस्तु यस्य नाम त्वक् अस्ति केशः अस्ति वालः अस्ति रोमाणि सन्ति सुवर्णनाभानि सन्ति सुवर्णाभानि सः हरिः अस्ति वर्णतः अश्वस्तु पीतकौशेय सत्प्रभः सः वर्णतः अश्वस्तु पीतकौशेयः सत्प्रभः अतः पीतकौशेयवर्णयुक्तः तस्य हयः अश्वः अस्ति वा इति द्रष्टव्यम् अत्र। हम्म। विष्णुः तस्य अश्वः स्यात् इति तु अर्थः न स्यात् अत्र अन्यः एव अर्थः स्वीकरणीयः। कल्पद्रुमकारः किं कथयति तद् पश्यामः एकवारम्। हम्म, में हरिहयः हाँ
तत्र सम्यक् लिखितवान्। कल्पद्रुमे क्षन्तव्य कल्पद्रुमे न वाचस्पत्ये वाचस्पत्ये सम्यक् लिखितवान्। सः किं करोति? लिखितवान् हरिनाम हरिवर्णः वा हयः यस्य, नाम यस्य हयस्य अश्वस्य नाम हरिः अस्ति, नाम तु भवितुमर्हति। हरिवर्णः, हरिः इति कश्चन वर्णः अपि अस्ति। सः हरिवर्णः वा अस्ति, हरिवर्णयुक्तः वा अस्ति हयः यस्य, हरिवर्णः कः तदेव पीतकौशेयसदृशः इति यथा अधुना श्लोकः दर्शितः तथा स्यात् वा इति तदपि द्रष्टव्यम्। अग्रे वाचस्पत्ये लिखितं हरिं विदित्वा हरिभिश्च वाजिभिः इति रघौ, नाम रघुवंशेऽपि तथा प्रयोगः अस्ति। तस्य हरिवर्ण तुरगत्वमुक्तम्। एवमेव। हाँ? हरिः इति वर्णविशेषवाचकशब्दः। सः अस्ति यस्य हयस्य, सः हरिहयः इन्द्रः। अग्रे किमस्ति? स्वराट्, स्वाराट्, स्वराट् न स्वाराट्, स्वाराट् शब्दविषये किं कथयति? आ, स्वः, स्वरशब्दः स्वर्गार्थे भवति। स्वर्गवर्गे आरम्भे एव पठितः। स्वः अर्थात् स्वर्गे अव्ययमस्ति, राजते। तर्हि स्वर इति अव्ययपूर्वकात् राजधातोः प्रकृते आम् किमुच्यते सत्सु दुष इत्यादि सूत्रद्वारा क्विप् भवति खलु। सत्सु दुषद्रुह दुह युज विदुभिदच्छिदजनी राजामुपसर्गेऽपि जिनी राजाम् इति आगच्छति तत्र सूत्र। राज षष्ठ्यन्तं तत्। राज नाम क्विप् प्रत्ययः भवति, तस्य सर्वलोपः भवति। तर्हि स्वर राज इति जातं खलु। स्वरराज इत्यनेन रोरि रेफे परे रेफः लुप्यते। स्वर एतस्य रेफस्य लोपः स्वराज। ढ्रलोपे पूर्वस्य दीर्घोण इत्यनेन दीर्घः स्वराज। जान्तः नाम जकारान्तः। तदनन्तरं व्रश्च व्रश्च सृज मृग यज भ्राजत् शशंसः इत्यनेन जकारस्य षकारः भवति। स्वाराश् जलाञ्जसन्त इत्यनेन तस्य डकारः भवति। स्वाराड् चर्त्वेन टकारः भवति अवसाने। स्वाराट्, स्वाराट् इत्यपि तस्य नाम अस्ति। अग्रिमं नाम अस्ति नमुचिः, नमुचिः इति। स्वारान् नमुचि सूदनः। मूले कथं पाठः अस्ति श्लोकस्य? स्वारान्, स्वारान् नमुचि सूदनः। पश्यामः, नमुचि प्रायः पृथक् अस्ति, सूदनः प्रायः पृथक् अस्ति इति भाति। आम् अत्र पश्यन्तु। हम्म, नमुचेः ततः अपि पूर्वमायान्तो न मुञ्चति। मोचिरु मोक्षणे न इति उपपदे मुञ्च धातो मुच्ल धातो लु एतस्य इति संज्ञा भवति। मुच् धातो इगुपदज्ञाप्रीरः कः इत्यनेन न न न इगुपदज्ञात् कित् इति उणादिसूत्रेण इन् प्रत्ययः भवति। तर्हि न मुच् इन् स च कित् अपि भवति, अतः लघुपदगुणः न भवति, मोच् न भवति। न मुच् इ न मुचि। ततः एकं सूत्रमस्ति, तस्य किञ्चित् इङ्गितं कुर्वन् अस्ति अत्र पश्यन्तु। न भ्राण्णपात्, षष्ठाध्याये न भ्राण्णपाद वेदानासत्या नमुचि। तत्र नमुचि शब्दः सूत्रकारेण पठितः। नमुचि नकल नकुल नखनपुंसकनक्षत्रनक्रणाकेषु प्रकृत्या इति, नाम प्रकृतिभावः भवति। न लोपो नयः इत्यनेन नयः नकारस्य लोपः न भवति इति भावः। अन्यथा अमुचि इति स्यात्, परन्तु सूत्रे न भ्राण्णपान् इति सूत्रे निपातनात् न लोपः न भवति, तन्न मुचि इति शब्दः सिद्धः भवति। सः कश्चन दैत्यः अस्ति, अथवा दैत्यस्य नामान्तरं नमुचिः भवति। नमुचेः सूदनः एषः वर्तते।
कः इन्द्रः शूदक्षरणे शोपदेशः धातुः धात्वादेशः सह इत्यनेन सकारादेशः भवति ततः नन्दिग्रहीपचादिभिर्ण्य चैतन्येन ल्युप् प्रत्ययः भवति ल्यु एतस्य यु अवशिष्यते अनादेशे सति सूदन इति जायते तर्हि नमुचेः एषः सूदनः अस्ति नाम तस्य क्षरणं करोति नाम विनाशं करोति इति अतः एषः नमुचिसूदनः अस्ति अस्तु मन्ये श्लोके कश्चन प्रश्नः चेत् वदन्तु अन्यथा समूहे यः प्रश्नः उपस्थापितः ये प्रश्नाः सन्ति तेषां चर्चां करोमि अस्तु महोदय महोदय अत्र महोदय यः प्रथमः शब्दः अस्ति वास्तोष्पति। आम् महोदय कुत्रचित् यः षष्ठी विभक्ते अन्तः अस् इत्युक्ते सकारः अस्ति। कुत्रचित् महोदय अयं सकारः नो चेत् शकारः निपात्यते। कुत्रचित् अत्र विसर्गस्य स्थाने सकारः भवति। कुत्रचित् आम् महोदय कस्कादिषु च इति सूत्रेण कस्कादि इति आकृति गणं मत्वा तत्र कार्यं अ, भवति। आम् व्याख्यानेन एव ज्ञायते महोदय। सत्य व्याख्यानेन एकं लक्ष्यं कदाचित् बहुविधैः प्रकारैः सिद्ध्यति तत्र वास्तोष्पतीति क्वचित् सूत्रेऽपि प्रयोगः पठितः अतः निपातनात् स्वीकुर्मः अथवा आकृतिगणत्वात् कास्कादिषु पठामः कानिचन लक्ष्याणि द्वित्रैः प्रकारैः साधयितुं शक्यन्ते क्लेशः नास्ति अस्तु महोदय गतवर्गे अपि समानरीत्या एकः शब्दः अस्ति महोदय दिवसपति। तत्तु आगच्छन् अस्मि अहम् हा, तत्र भवता उक्तं दिवस्पति इत्यत्र षष्ठ्यः अलुक् अथवा विसर्गस्य सः इति सूत्रम् तत्र अलुक् एव प्रतिपादितः अस्ति पश्यतु अ, हा तत्र महोदय व्याख्याने काचित् कश्चन चर्चा। न्यायः उक्तः अस्ति चर्चा अस्ति हा, वदामि तत्र हा अत्र पश्य दिवः तत्पुरुषे कृते बहुलमिति बहुलग्रहणात् अकृत्यगवीति मुकुटः तन्न अस्य तु खण्डनं कृतमस्ति पातेर्डतिथि उणादिसूत्रसत्वात् आम् नाम पतिशब्दः कृदन्तः सिद्ध्यति किं कथयति तत्पुरुषे कृते बहुलमिति बहुलग्रहणात् अकृत्यपि नाम कृतप्रत्ययः यदा परतः नास्ति तदा अपि अलुक् नाम अलुक् भवति इति मुकुटः तन्न किमर्थम् यतः दिवस्पतिः पतिः इत्यत्र पतिशब्दः डति प्रत्ययान्तः वर्तते एषः कृत्सु अन्तर्भवति कृत् प्रत्यये अन्तर्भवति अतः बहुलग्रहणात् अकृत्यपि अलुक् इति न वक्तव्यम् साक्षात् कृतपरकत्वम् अस्ति एव खलु अतः तत्पुरुषे तत्पुरुषः च अत्र अस्ति एव खलु तत्पुरुषः अस्ति एव दिवः पतिः अत्र महोदय अस्मिन् सूत्रे महोदय पूर्वपदं सप्तमी अन्तम् अपेक्षते न महोदय। कुत्र तत्पुरुषे कृति। तत्र सप्तम्यन्तस्य अस्ति वा तस्य आ, हलदन्तात् सप्तम्याः संज्ञायाम् अलुक् सत्यं ततः सप्तमी अत्र हम्म, अत्र दिवा इति षष्ठ्यन्तम् अस्ति अतः। तत्र सप्तमी इति अनुवर्तते तदेव एकक्षणं तदेव अतः एव तत्पुरुषे कृतिबहुलम् अतः एव बहुलम् इति ग्रहणम् आश्रितवान् सः कः कश्चन मुकुटाचार्यः बहुलग्रहणात् तु बहु किमपि सम्भवति सम्यक् अत्र महोदय बहुलग्रहणात् सप्तम्य अन्तं विहाय अपि शक्यते महोदय शक्यते अस्ति। शक्यते बहुलग्रहणं तु सूपर् पावर् अस्ति क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः नाम यत्र प्रवृत्तिः न भवति यत्र प्रवृत्तिः न जायते तत्रापि प्रवृत्तिं कारयति बहुलं तादृशं भवति बहुलम् अपि च बहुलग्रहणं तथा विकटं नास्ति बहुत्र तथा कार्याणि स्वीक्रियन्ते परन्तु एषः तु नाङ्गीकरोति व्याख्याता एषः कथयति वस्तुतः षष्ठ्याः पतिपुत्र अस्मिन् सूत्रे आगतः अस्ति एषः शब्दः कः पश्यन्तु
दृश्यते फलकम्। दृश्यते महोदय। अत्र पश्यन्तु षष्ठ्याः पतिपुत्र पुत्रशब्दः आगतः परन्तु एतद् वेदे अस्ति इति कथयति पश्यन्तु काशिकां पश्यन्तु अत्र पुत्र छन्दसि इति अस्ति महोदय, अनुवृत्तिरूपे। विवस्पुत्राय सूर्याय इति तत्र छन्दसि इति अनुवर्तते अग्रे कथयति वस्तुतः षष्ठ्याः पतिपुत्र इति सत्त्वविधानसामर्थ्यात् लोकवेदसाधारण्येन नाम तेन सत्त्वविधानसामर्थ्यात् लोके अपि वेदे अपि लुक् ज्ञाप्यते तत्र कश्चन न्यायः आश्रीयते वृद्धकुमारीवरन्यायः तं न्यायम् अत्र भाष्ये उक्तवन्तः अयन्यायश्च नमुना इति सूत्रे भाष्ये कृता उपन्यस्तः वृद्धकुमारी इन्द्रेण उक्ता वरं वृणीष्व नाम काचित् वृद्धकुमारी अस्ति वृद्धा काचित् कुमारी यत् वरस्य वर्णं कुरु सा वरम् अवृणीत पुत्रा में बहु क्षीर घृतमोदनम कांस्य पात्र्यां भुंजीरन कि मेरे जो बच्चे हैं पुत्र हैं वो बहुत सा दूध घृत ओदन इत्यादि जो है कांसे की थाली में खाएं ऐसा वर ऐसी कुमारी ने मांगा जो कुमारी वृद्ध है। ऐसा कुमारी तो वृद्ध होती ही नहीं है तथापि तृका विवक्षा द्रष्टव्य न च तावत् अस्याः पतिर्भवति। तावत् अस्याः पतिः भवति कुतः पुत्राः नाम या वृद्धकुमारी या भवति तस्याः पतिः न भवति तर्हि पुत्राः अपि कुतः कुतो गावः गावः अपि कुतः कुतः धान्यं धान्यमपि कुतः तत्र अनया एकेन वाक्येन पतिः पुत्राः गावः धान्यम् इति सर्वं गृहीतं संभवति इति। हम्म, परंतु इस न्याय की यहाँ पर कंप्लीट एप्लीकेशन तब तक स्पष्ट नहीं आएगी जब तक हम नमूने का सूत्र भाष्य प्रसंग सहित नहीं देखेंगे समीचीनम् अतः तत्र अनुसन्धानस्य विषयः अस्ति परन्तु एकः विषयः इतोपि अनुभूयते एतावत् सर्वं बृहद् न्यायं स्वीकृत्य पुनः तस्य एप्लिकेशन् अपेक्षया तत्पुरुषे कृते बहुलम् इत्यत्र बहुलग्रहणसामर्थ्यादपि वक्तुं शक्यते इति चिन्तयामि तथापि अस्तु व्याख्यातुः एषः एतद् मतमस्ति अत्र विस्तरेण महाभाष्यं द्रष्टव्यम् एतस्य न्यायस्य अवगमनाय। अग्रे अपि महोदय लिखिता अत्र कस्कादिषु च। उपरि खलु हा आमाम्। कस्कादित् कस्कादित्वात् सः हाँ सः एकः उपायः यत्तु षष्ठ्यापदिपुत्रिति सत्त्वम् इति मुक्तेन तन्न तस्यापि खण्डनमस्ति न न इतः पूर्वम् एषः प्रकारः तु व्याख्यातुं सम्मतः एव परन्तु तत्र अहं तु गौरवं पश्यामि सम्यक् अस्ति कस्कादिषु कस्कादित्वात् सकारादेशः उत्तममेव सः तस्य गणस्य वा कृतिगणत्वं स्वीकरणीयं भवति अतः गौरवं तु नाम कार्यं तु स्वीकरणीयमेव भविष्यति अतः कस्कादिगणस्य आकृतिगणत्व स्वीकारो वा अतो तत्पुरुषे कृति बहुलम् इत्यत्र बहुलग्रहणात् सत्त्वविधानं वा मम दृष्टौ तु उभयथापि सङ्गतम् अस्तु अस्तु। अथवा विसर्गस्य किं वासवः इति ज्योत्स्नादिगणः इति आकृतिगणः वा कुत्र आगतः एषः वासवो देवः ज्योत्स्नादित्वात् अण् हा तथैव मन्तव्यं खलु सुत्रामा इति अत्र उदु उपसर्गेण अपि सः उक्तः हा तस्य चिन्तनं सूत्रामा इति रूपसिद्धौ कृतं वर्तते कथं समन्वयम् अत्र उक्तं खलु एतेन कश्चन अन्यः प्रकारः अपि उक्तः कुत्र गतः सूत्रामा कश्चन शब्दः आगतः आसीत् खलु हम्म। अग्रे महोदय अग्रे। वृषा इति आगतं हा उपरि अस्ति सूत्रामा अन्येषामपि दीर्घत्वे सूत्रामा सु उद् सूत् दीर्घादपि कः धातुः स्वीकृतः अत्र त्रयं पालनं हा सु उद् त्रयी मनिन् सूद् त्रामा त्रयी धातोः मनिन् प्रत्यये त्रामा इति साधितः खलु त्रामन् शब्दः
शर्मा शर्माणो शर्माण अथवा राजा राजानो राजानः त्रामा इति सिद्धम् सूद त्रामा खरिचैतन्येन चर्तुं विधाय दकारस्य तकारः सूत त्रामा सूत्राम तकारद्वयं तकारद्वयं श्रूयेत उदः दकारस्यापि एकः तकारः भविष्यति एतेन अन्येषामपि इति दीर्घत्वे कस्य दीर्घः सूत्राम इति वदन् न वदन् मुकुट एतत् मुकुटस्य विषयः अस्ति एतत् त्यजामः परन्तु आम् अत्र तु सु उद् इत्यत्र सवर्णदीर्घेणैव दीर्घः उकारः लभ्यते आम् आम् महोदय। सम्यक् आम् किन्तु अत्र महोदय स्वर्ण दीर्घे कृते दीर्घत्वं तु प्राप्नोति, किन्तु महोदय दकारस्य लोपः अपि अस्ति महोदय। हाँ झरोझरि सवर्णे प्रायः तद् द्रष्टव्यं जरोझरि विकल्पेन सुवर्णे जरोझरि सुवर्णे महोदय झल् परस्य झरोझरि इति न महोदय, अत्र उकारस्य परे। हाँ हलः परस्य नास्ति खलु हाँ आमाम् हलः एकक्षणं सुतरम एकक्षणं हलः परस्य झरः हलं दकारं स्वीकुर्मः क्षणाय एकक्षणाय हलः परस्य झरः ततः त्रा इत्यत्र विद्यमानः यः तकारः सः झल् प्रत्याहारे अन्तर्भवति खलु भवति हम्म, तकारानन्तरं यः रेफः सः झल् प्रत्याहारेण अन्तर्भवति एवं खलु हय वरट् आम् झभेत् सत्यं तर्हि तेन न स्यात् तर्हि तकारद्वयं भवेत् तत्र सूत्राम इत्यत्र तकारद्वयं स्यात् इत्येव भाति एवं खलु अस्तु। ज्योत्स्ना आदित्वात् महोदय, ज्योत्स्ना आदि अ, सर्वत्र महोदय केचन एव शब्दाः तत्र परिगणिताः। चिन्ता नास्ति आकृति तत् आकृतिगण इति कुत्रचित् न अङ्कितः महोदय। चिन्ता मास्तु तत्र प्रयोगवशात् अस्तु गणानां निर्धारणं प्रयोगाधीनं भवति आकृतिगणत्वं वा अथवा कथं तत् प्रयोगाधीनं भवति अस्तु अस्तु। प्रयोगः यथा तथा भवति सम्यक् हा, अत्रापि महोदय अद्यतन्यकक्षायाः प्रथमशब्दः अस्ति वास्तोष्पति। अत्रापि महोदय यः शकारः अत्र निपातनेन न महोदय। न निपात्येन निपातनेन हा, अस्तु कस्कादिषु इत्यनेनापि तद् अपरः उपायः उक्तः खलु कस्कादिषु इति अस्तु। सत्त्वमपि करोति षत्वमपि करोति इणः हा परतः यदि विसर्गः तस्य षत्वम् अन्यथा सत्त्वम् सत्यं महोदय, सत्यम्। अस्तु महोदय, धन्यवादः। अस्तु मङ्गलाचरणं कश्चन प्रश्नः अन्येषाम् अस्तु ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेवितामक्षयो धीरासश्रिये चामृताय च एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र स्वर्गवर्गस्य प्रथमकाण्डस्य स्वर्गवर्गस्य द्वाचत्वारिंशः पाठः अस्माकं कृते सम्पन्नतां गतः अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः अ, शुभदिनम् धन्यवादः महोदय।